गणेशपुराणं क्रीडाखण्ड विंशोऽध्यायः। अन्धखाम्भासुरतुङ्गानान्दः वधः। व्यास उवाच काशीराज गृहे ब्राह्मन् विवाहः स कदाभवत् तन्ममाचक्ष्व भगवन् विस्तरात् चतुरानन। क उवाच एकैकं नश्यतेरिष्टम् अपरं याति वै पुनः अस्मिन्नष्टे करिष्यामीत्येवं यावद्विचार्यते। कोपे च कन्धरे नष्टे त्रयोऽप्यन्त्ये उदीरिताः अन्धकोऽम्भासुरस्तुङ्गो राक्षसाक्रूरदर्शनाः। जिघांसया गताबालं ततो युद्धम् अवर्तत। श्रुत्वा येषां तु सङ्ग्रामं ब्रह्माद्या प्राप्पलन् भयात्। दिग्गजा मर्दितायैस्तु विबोधानां तु कथ कदायं कश्यपसुतो भविता दृष्टिगोचरः। नाशयामोऽणे कधातम् इति व्यवसितभृशम् यावन्त प्रेषितवीरास्तावन्तो निधनं गताः। वयमेनं हनिष्यामो जित्वा यामो न वै गृहान् वह्निरूपं समास्थाय दाहयामो मुनेसुतम्। अन्धकस्त्वब्रवीत्तत्र तमसा व्याप्य खं दिशः अन्धकारं करिष्यामि धरायामथ सर्वतः। ततः परस्परदृशिर्न स्यात्तेषां कदाचन अम्भासुरो ब्रवीत्तत्र महीं सर्वां जलेनः। आपुरं प्लावयिष्यामि समन्तान्न गतिर्भवेत्। तुङ्गो ब्रवीदहं तुङ्गो गिरिर्भूत्वा पुरीं तुत आलोड्य चूर्णयिष्यामि सपक्ष इव पर्वतः। अन्धकारे जले वह्नौ पर्वते सर्वतस्थिते। कोऽपि गन्तुं न शक्नोति कथं बालो गमिष्यति। एवं निश्चितसङ्कल्पा जगर्जुस्ते त्रयो भृशम्। तेषां गर्जितशब्देन कम्पितं भुवनत्रयम्। तत्यजुर्निजवेलान्तं सागराक्षुभितोदकाः। ततो रविं समाच्छाद्य तस्थौ तत्रान्धकासुरः। अन्धकारे महाघोरे न प्राज्ञायत किञ्चन। अकस्मात् रजनी प्राप्ता व्यवसाय परैर्जनैः। स्नानासक्तेर्जपासक्तेर्होमासक्तेर्निर्भिस्तदा। स्नानासक्तेर्जपासक्तेर्होमासक्तेर्नृभिस्तदा। तपस्सु वेदघोषेषु विवाहोपनयदिषु कीर्तनेषु पुराणेषु द्विजदेवार्चनादिषु सक्तैर्नानाविधैर्लोक्यैर्निशाप्राप्ता व्रतादिषु जजल्पु किमो विन्ध्योऽयं रुणद्धि सूर्यमण्डलम्। अथवा प्रलयो भावी ओपरागसमागतः सभायाम् ऊचुरासीनं रजानम् इति पण्डिताः
तर्कयन्ति यावदेव गावो स्वगृहान्तरम् असम्भावितवेलासु चक्रुर्दीपान् गृहे गृहे कथमस्तम् इतिर्जाता न पाको न च भोजनम् व्यस्मयन्त तदा नार्यो दुदुहुर्गाश्च काश्चन दीपिकाभिः काष्ठदीपैर्व्यवहारं जनास्तदा चक्रुर्दुःखेन कार्याणि वाणिजो ब्राह्मणादयः सेवकानां महानन्दः कामिनां चाभवत्तदा सालसानां प्रसुप्तानां निद्रालूनां तथैव च एवं कृते छान्दकेन नाम्ना चाम्भासुरस्तदा मेघरूपेण ववृषे धाराहस्तिकरोपमाः शम्पाप्रकाशतो लोकाः क्षणमीक्षां प्रचक्रिरे जलधारा भयात् सर्वे गृहमध्ये स्थिरास्तदा प्रासादान्यपतन् केचित् गृहाणां भित्तिका अपि अन्तः केचित् बहिः केचिन्मृता जनचयास्तदा झञ्झावात हतावक्षा पतिता धरणीतले सौदामिनीभिर्निर्दग्धा द्रुमा गृहचया बहु उत्तिराभिर्नदीभिः सा समुद्रैरिव सम्प्लुता नगरी सर्वलोकाढ्या सर्वसत्त्वसमाकुला कवच प्रलयं दैत्यमायां च ज्ञात्वा स करुणाकरः विनायको करोन्माय बलेन वटमुच्चकैः निर्ममे तत्क्षणादेकलतागुल्मैः सुशोभितं शतयोजनविस्तीर्णं जटाशाखासमन्वितम् पक्षिरूपेण तत्रासो स्थितो गगनलेहिनी पक्षौ भूमौ प्रतिष्ठाप्य स्पृशं च शिरसा नमः प्रकाशयामास पुरीं पीत्वा चञ्च्वा जलं महत् करेणाशोषयद्वन्यकरीव पल्वलोदकम् जनाहर्धाद्धि जगदोर्गतो विघ्नो गतं जलम् गतेऽन्धकारे ददृशुर्वटं सान्द्रतरं च तम् पक्षिणं चाद्भुताकारं न दृष्टं न च वैश्रुतं सर्वे जना ययुस्तत्र न्यग्रोधे स्थातुमुत्सुकाः अश्वैर्गजैरथैरुष्ट्रैः शिबिकाभिर्नृभिस्तुतैः स्त्रीभिर्दासैः काशीराजो वटस्याधसमाययो पशव सारमेयाश्च बिडालावनगोचराः विनायकप्रभावेन न वृष्टिस्तत्र नोतमः चक्रु सर्वे पूर्ववत्ते वर्णाकर्म यथाविधि पौरासद्व्यवसायेषु समसज्जन्त पूर्ववत् सर्वेषां रक्षणं कर्तुं पक्षिरूपमधारयत् जगदीशो गणेशो नु न जानीमोऽत्र किञ्चन विस्तार्य पक्षान् वृष्टिं यो न्यषेदी दैत्यकारितां वृष्टिं सोल्कां सकरकां स्वयं सेहे सुख्येन सह इति लोकास्तर्कयित्वा स्थिता निर्व्याकुलास्तदा
एकादश गता घस्रा एवं तत्र स्थितस्य च नाज्ञासीत् कोऽपि चरितं विनायककृतं द्विज दृष्ट्वा विनायकं बालं क्रीडन्तं बालयूथगम् ततो दैत्यो क्षीणशक्ति निश्चेष्टो समपद्यत तुङ्गो जगर्ज बहुधा नादयन् प्रदिशो दिशः गिरिरूपं समास्ताय हनिष्ये पक्षिणं क्षणात् ब्रुवन्नेवं बभूवाशो पर्वतो भूत्तदैव सः सरो नदी समायुक्तः पञ्चयोजनविस्तृतः दिव्योषधीभिर्दीप्ताभिर्भासयन् गगनं दिशः नानापक्षी समायुक्तो बाणवाश्रममण्डितः सपक्षं पर्वतं दृष्ट्वा पतमानं स पक्षिराट् उड्डीय परिबभ्राम वारयामास तज्जलम् घूर्णयन् पक्षवातेन जङ्गमं जगत् प्रस्थाने पतिता भूमौ पर्वतानामितस्ततः चञ्च्वा दद्रे स तुङ्गाद्रिं काश्यपे फणीनं यथा सह तेन भ्रमन् केशो लक्षयन् दानवावुभो अन्धकं चरणैकेन परेणाभासुरं च सः अतिक्रम्य भुवर्लोकमियय स महाखगः अतिभ्रमणः किन्नास्ति तप्ताश्च सूर्यरश्मिभिः निपेतुर्व्यसवो भूमौ त्रयपर्वतसन्निभाः पतन्तश्चूर्णयामासुर्वनान्युपवनानि च द्रष्टुं दैत्यशरीराणि स्त्रीबालसहिता जनाः ययुस्ते नगराभ्यासे वीक्ष्याश्चर्यं परं ययुः खण्डानि तच्छरीराणां खण्डशैला इव बभुः निरस्य मायां दैत्यानां ततो लोकाविसिष्मिरे वटं तं देवरूपेण ददृशुर्न च वै पुनः अन्तर्यिते वटे पक्षी रूपं तद्याजसोर्भकः ततो विनायकं बालं काशीराजो लेलिङ्गः पृष्ट्वा कुशलसम्प्रश्नं नगराश्च नृपाश्च तम् पुपूज परमप्रीत्या विघ्ननाशं विनायकं प्रशंसोर्मुदा देवं कश्यपस्य सुतं जना न जानीमो वयं देवं मायां दैत्यकृतां पराम् सामर्थ्यं ते गुणांश्चापि यत्र वेदा वैकुण्ठिता लीलया रक्षितः सर्वे मोचिता बहु सङ्कटात् वातागता विनाशं च उत्पाताश्चैव वृष्टयः भाति बिम्बं रवे सम्यक् अन्धकारे गते लयम् मनांसि सर्वलोकाम्ना प्रसन्नानि मुदा तदा नद्यप्रसन्नसलिलाः सर्वमासीत् यथा पुरा ववर्षो पुष्पवर्षाणि देवदेवे विनायके नानावाद्यनिनादैस्तेऽलङ्कृतं पुरमाविशन् ददुर्दानानि विप्रेभ्यो देवो न प्रीयतामिति शान्तिहोमं विधायासो नृपोदाद् गोधनं बहु
विसृज्य सर्वान् भुभुजे विनायकयुतो नृपः विसृज्य सर्वान् भुभुजे विनायकयुतो नृपः। इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते दैत्यत्रयवधो नाम 20तमोऽध्यायः।